श्रीसत्यनारायणाष्टकम् आदिदेवं जगत्कारं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवकोवि प्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे सङ्कटे सङ्गरेयं जनः सर्वदा स्वात्मविनाशनाय स्मरेत् पीडितः पुण्यकृतो भवेद् यत् प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे वञ्चितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्त्याय भक्तिप्रियः सर्वभूताशयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यस्य तुङ्ध्वजो ये भवन विश्रुता तस्य भक्त्यामरः लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्मा बालतॄणां धार्यते सृजते पालयते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्तिप्रियं वन्दितं देववृन्दैः मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे फलश्रुतिः अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानिव शुष्कानि सर्वाणि वहि श्रीसत्यनारायणाष्टकं सम्पूर्णम्।